Okay. We'll move on to chapter number 7, and then we'll come back to revise chapter number 2, I think. Let's start. Archana Rajagopalan. अथ सप्तमोऽध्यायः. अथ सप्तमोऽध्यायः. अथ सप्तमोऽध्यायः. श्रीभगवान् उवाच. श्रीभगवानुवाच. श्रीभगवानुवाच. मय्यासक्तमनाः पार्थ. मय्यासक्तमनाः पार्थ. मय्यासक्तमनाः पार्थ. योगं युञ्जन्मदाश्रयः. योगं योगं युञ्जन्मथाश्रयः. मय्यासक्तमनाः पार्थ. योगं युञ्जन्मदाश्रयः. मय्यासक्तमनाः पार्थ. योगं युञ्जन्मताश्रयः. मय्यासक्तमनाः पार्थ. योगं युञ्जन्मताश्रयः. Okay, for those of you who joined now, we are doing chapter number 7 and we are at verse number 1. We just completed the first shloka. We are still doing it. Asamshayam samagram mam. असंशयं समग्रं माम्. असंशयं समग्रं माम्. यथा ज्ञास्यसि तच्छृणु. यथा ज्ञास्यसि तच्छृणु. यथा ज्ञास्यसि तच्छृणु. असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु. असंशयं समग्रं माम्. यथा ज्ञास्यसि तच्छृणु. असंशयं समग्रं माम्. यथा ज्ञास्यसि तच्छृणु. तच्छृणु. नु short, no? You'll Okay, ending. तच्छृणु. Okay, तच्छृणु. Okay. Next person. Deepak. ज्ञानन्तेऽहं सविज्ञानम्. ज्ञानं तेऽहं सविज्ञानम्. ज्ञानं तेऽहं सविज्ञानम्. इदं वक्ष्याम्यशेषतः. इदं वक्ष्याम्यशेषतः. इदं वक्ष्याम्यशेषतः. ज्ञानन्तेऽहं सविज्ञानम्. इदं वक्ष्याम्यशेषतः. ज्ञानं तेऽहं सविज्ञानम्. इदं वक्ष्याम्यशेषतः. ज्ञानं तेऽहं सविज्ञानम्. इदं वक्ष्याम्यशेषतः. यज्ञात्वा नेह भूयोऽन्यत्. यज्ञात्वा नेह भूयोऽन्यच्च. यत् अन्यत् भूयोऽन्यत्. यज्ञात्वा नेह भूयोऽन्यत्. यज्ञात्वा नेह भूयोऽन्यत्. ज्ञातव्यमवशिष्यते. ज्ञातव्यमविशस्यते. ज्ञातव्यमवशिष्यते.
यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते नेक्स्ट वन ज्योति मैम मनुष्याणां सहस्रेषु मनुष्याणां सहस्रेषु कश्चिद्यतिति कश्चिद्यतति सिद्धये कश्चिद्यतति सिद्धये मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः कश्चिन्मां वेत्ति तत्त्वतः पद्मा भूमिरापो नलो वायुः भूमिरापो नलो वायुः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च खं मनो बुद्धिरेव च खं मनो बुद्धिरेव च अहंकार इतीयं मे अहंकार इतीयं मे अहंकार इतीयं मे भिन्ना प्रकृतिरष्टधा भिन्ना प्रकृतिरष्टधा भिन्ना प्रकृतिरष्टधा नेक्स्ट उमा मैम अपरेयमिति स्वन्याम सॉरी मैम अपरेयमिति स्वन्याम अपरेयमिति स्वन्याम अपरेयमिति स्त्वन्याम् अपरेयमिति स्त्वन्याम् कृतिं विद्धि मे पराम प्रकृतिं विद्धि मे पराम् प्रकृतिं विद्धि मे पराम् जीवभूतां महाबाहो जीवभूतां महाबाहो जीवभूतां महाबाहो ययेदं धार्यते जगत् ययेदं धार्यते जगत् ययेदं धार्यते जगत् Ma'am, are we not telling the shloka in full? We'll tell. Archana Mishra ma'am. Okay, we'll Archana Raj. Oh, you started this. We'll go to Deepak. Hello, this is Mishra. Can Hello. you hear me? Yeah, this is my turn. Yeah, it's your turn, ma'am. So it's chapter 6, shloka number 6. Chapter 7.
Okay, yeah, yes, chapter number 7. Yes. Sorry, I said 6. Okay. Please, एतद्योनीनि भूतानि etad yoni ni bhutani. one more time. Okay. Etad yoni ni bhutani. It's dyo, ma'am. एतद्योनीनि dyo. Okay. एतद्योनीनि भूतानि एतद् योनीनि भूतानि सर्वाणीत्युपधारय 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 सर्वाणि इत्युपधारय सर्वाणि इत्युपधारय. If you say sarvaniti upadharaya, that's the split, ma'am. Sarvaniti. You can chant that way. Sarvaniti upadharaya. That way is fine. We are combining it. Sarvanit. Niti will become nityupadharaya. Okay, can you repeat again? Sarvanityupadharaya. सर्वाणि उपधारय Okay. सर्वाणि उपधारय. Aham Is it कृत्स्नस्य जगतः अहं कृतस्य जगतः कृत्स् अहं कृतस्य जगतः कृत्स्नस्य न it's कृत na actually na nasya कृत्स्नस्य aham okay. कृत्स्नस्य जगतः अहं कृतस्य जगतः Hmm. अहं कृतस्य जगतः प्रभवः प्रलयस्तथा प्रभवः प्रलयस्तथा प्रभवः प्रलयस्तथा प्रभवः प्रभवः plus pra will become if प्रभवः Vaf, ma'am. Va and if. okay. Repeat. प्रभवः Prabhavaf. प्रभवः okay. You have to say it with you need more stability when you say if. Prabhavaf. I'm not saying Prabhavaha. प्रभवः. Like, don't, I think I don't have the proper book. That is the. yeah. I think there is another book for the how to like a chant. Yeah. But You can just repeat after me, ma'am, for now. Prabhavaf. Pralayas. प्रभवः प्रभवः प्रलयः तथा प्रभवः प्रलयः तथा Pralayas. Is no sa is half. Pralayas. Tatha. प्रभवः प्रलयस्तथा Good. प्रभवः प्रलयस्तथा. Deepak. Is that right? Yeah, that's correct. Deepak. Maya saktamana partha yogam yunjanmadasrayaha. First one. Oh, the first one. Okay. मय्यासक्तमनाः पार्थ योगं युञ्जनमदाश्रयः Yogam yun. First stop is yun. Second stop jan. Janmadasrayaha. युञ्जन्मदाश्रयः मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः
मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु. असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु तच्छृणु. Nu should be crisp. तच्छृणु असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु. असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु Okay, next. Archana Rajagopalan. Jnanam teham savignanam idam vakshyam yasheshataha. ज्ञानं देहं सविज्ञानम् इतं वक्ष्याम्यशेषतः ज्ञानं देहं सविज्ञानम् Not deham, teham. तेहम् ओके ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते. यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते I think Litika just joined. We're doing chapter number 7, verse number 3. Okay, Jyoti ma'am. Manushyanam sahasreshu kaschidhyati. You ma'am, you said this last time also. No? Yes, ma'am. Yeah, I said this. Okay, Litika, you third one, chapter 7, third. Manushyanam sahasreshu. मनुष्याणां सहस्रेषु Kaschidhyatati siddhaye. कश्चिद्यतति सिद्धये कश्चिद्यतति सिद्धये Yatataamapi siddhanam. यतथामपि सिद्धानां Mam vetti tattvatah. कश्चिन्मां वेति तत्त्वतः कश्चिन्मां वेति तत्त्वतः Jyoti ma'am. Bhumirapo nalo vayuhu. भूमिरापो नलो वायुः भूमिरापो नलो वायुः Kham mano buddhirev cha. खं मनो बुद्धिरेव च खं मनो बुद्धिरेव च. We are supposed to do whole line, mama. Sorry. Yeah. Bhumirapo nalo vayuhu. Kham mano buddhirev cha. भूमिरापो नलो वायुः खं मनो बुद्धिरेव च भूमिरापो नलो वायुः खं मनो बुद्धिरेव च. अहंकार इतीयं मे. अहंकारम् इतीयं मे भिन्ना प्रकृतिरष्ट. Yeah. Sorry, ma. Whole line. I forgot to say. Okay. अहंकार इतीयं मे भिन्ना प्रकृतिरष्टदा अहंकार इतीयं मे
भिन्ना प्रकृतिरष्टदा अपरेयमिति अन्याम् कृतिं धीमे पराम् अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूतां महाबाहो ययेदं धार्यते जगत् जीवभूतां महाबाहो ययेदं धार्यते जगत् जीवभूतां महाबाहो ययेदं धार्यते जगत् मम ये तद्योनीनि भूतानि सर्वाणीत्युपधारय एतद्योनीनि भूतानि सर्वाणीत्युपधारय एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा अर्चना मिश्रा मैम नेक्स्ट वन मत्तः परतरं नान्यत् From the one question, which one? 6th one or 7th? Or 7th, okay. 7 Mattah para mattah taram. Can you repeat again? Yeah, I'll do that. This is a rule, ma'am. Mattaha plus pa. When I say ha, I'm referring to those two dots. So that's called visargam. Any visargam followed by pa or pra, whatever, will become if. We have seen this in the earlier line as well. Prabhavaf, right? Same rule here. Mattaf, if will come. Mattaf parataram nanyat. Mattah para taram nanyat. Mattah para taram nanyat. Kinchidasti dhananjaya. Kimchit asti dhananjaya. Kimchit asti dhananjaya. Mattaf parataram nanyat. Kinchid asti dhananjaya. Mattah parataram nanyat. Kimchid asti dhananjayam. Dhananjaya. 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 Not dhanam, ma'am. It's na. Okay. Dhananjaya. Dhananjaya. Okay. Mattah parataram nanyat. Kimchid asti dhananjaya. Mattah parataram nanyat. Kimchid asti dhananjaya. Okay. Nan, not yat, nan yat. Okay. Nanyat. Nanyat. Mai sarvamidam. We'll say the next line, ma'am. Mai sarvamidam protam. Repeat, ma'am. Mai sarvam idam protam. Mai sarvam idam protam. You can adjust the timing of mai. Mai is short. Mai, that's it. Not mai. Mai Mai. idam protam. Mai sarvam idam protam. Mai sarvam idam protam.
सूत्रे मणिगणा इव सूत्रे मणिगणा इव सूत्रे मणिगणा इव. Okay. Gana is a or just gana? Manigana. Mani Gana. iva. मयि सर्वम् इदं प्रोतं सूत्रे मणिगणा इव. मयि सर्वम् इदं प्रोतं सूत्रे मणिगणा इव. मयि सर्वम् इदं प्रोतं सूत्रे मणिगणा इव. Archana Rajagopal. Next one. Rasohamapsu kaunteya. Archana Rajagopal. Sorry, I was talking on mute. Can you tell me Rasohamapsu kaunteya? Rasohamapsu kaunteya. Prabhasmi shashi suryayoh. Prabhasmi sasi suryayoho. Prabhasmi sasi suryayoho. Shashi. Okay. Both are same. Sashi. Shashi. Sashi suryayoho. Okay. Rasohamapsu. Rasoham plus apsu. I think you said that way. You can combine and say Rasohamapsu kaunteya. Prabhasmi shashi suryayoho. Rahohamapsu count. Rason. Sorry. Rasohamapsu kaunteya. Prabhasmi shashi suryayoho. Rasohamapsu kaunteya. Prabhasmi sashi suryayoho. Pranavas sarvavedeshu. Pranavasarvavedeshu. Pranavasarvavedeshu. Shabdah khe paurusham nrishu. Shabdakhe paurusham nrishu. Shabdakhe paurusham nrishu. Next, Deepak. Punyo gandhav prithivyancha. पुण्यो गन्धः पृथिव्यां च पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ. तेजश्चास्मि विभास्वसौ तेजश्चास्मि विभास्वसौ विभावसौ. भावसौ पुण्यो गन्धः पृथिव्याञ्च तेजश्चास्मि विभावसौ. पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु. जीवनं सर्वभूतेषु जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु. तपश्चास्मि तपस्विषु तपश्चास्मि तपस्विषु जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु. जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु. Okay, next. Jyoti ma'am. Bijam mam sarvabhutanaam.
बीजं मां सर्वभूतानां बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् विद्धि पार्थ सनातनं विद्धि पार्थ सनातनम् बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिमतामस्मि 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 तेजस्तेजस्विनामहम् तेजस्तेजस्विनामहं तेजस्तेजस्विनामहम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बुद्धिर्बुद्धिर्मतामस्मि तेजस्तेजस्विनामहं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् पद्म बलं बलवतां चाहम् பலம் பலமதாம் அஸ்மின்னு இங்க இருக்கு மேம். ஓகே, பலம் பலமதா சாஹமா மேம். चाहम् ஓகே, பலம் பலவதா சாஹம். का one more time. பலம் பலவதா சாஹம். कामरागविवर्जितम् कामरागविवर्जितं कामरागविवर्जितं. What is there in your book? Balam balavatam बलं बलमताम् अस्मि कामरागविवर्जितम्. asmi. Okay, maybe meaning is same. Don't know. Okay, balam balavatam asmi कामरागविवर्जितम् बलं बलमतामस्मि कामरागविवर्जितं बलं बलवतामस्मि कामरागविवर्जितम्. धर्माविरुद्धो भूतेषु धर्माविरुद्धो भूतेषु धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ कामोऽस्मि भरतर्षभ कामोऽस्मि भरतर्षभ. धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ. ये चैव सात्विका भावाः ये चैव सात्विका भावाः ये चैव सात्विका भावाः. सात्विका, just hold that first term. सात्विका सात्विका भावाः सात्विका भावाः सात्विका भावाः. राजसास्तामसाश्च ये राजसास्तामसाश्च ये राजसास्तामसाश्च ये चैव सात्विका भावाः राजसास्तामसाश्च ये चैव सात्विका भावाः राजसास्तामसाश्च ये
ये चैव सात्विका भावाः राजसास्तामसाश्च ये Matta ye is always dirgham, okay? Even if there is no matra, ye always is long. Matta ye veti tan vidhi. मत्त एवेति तान् विद्धि मत्त एवेति तान् विद्धि Natvaham teshu te mayi. न त्वहं तेषु ते मयि न त्वहं तेषु ते मयि Shall we revise chapter number? We finished 1, right? I think we finished. Yeah. Revise chapter number 2. I'll just stop the recording and